हरि ओं छात्राः, संवेदपाठनार्थं सर्वेषां हार्दं स्वागतम्। छात्राः, देवः कुत्र अस्ति? अत्र तत्र पश्यन्तः सन्ति वा? सत्यं, देवः सर्वत्र अस्ति। देवः सर्वव्यापकः, नानारूपधरो भूत्वा भक्तान् पालयति। भक्ताः अपि नानारूपेषु देवं पश्यन्ति, स्तुवन्ति, प्रार्थयन्ति च। स्तुति इत्युक्ते प्रशंसा इति अर्थः। प्रशंसा, देवः स्तुतिप्रियः। प्रशंसां सर्वे इच्छन्ति न वा? सर्वे प्रशंसाम् इच्छन्ति। शालायामपि छात्रान् उत्तमः, गुड् इति वदन्ति चेत् सन्तोषः भवन्ति न वा छात्राः? तथैव देवः अपि स्तुतिप्रियः। स्तुति कुर्मः चेत् सः अस्माकम् अभीष्टं शीघ्रं पूरयति। प्रार्थना, प्रार्थना इत्युक्ते किं? प्रार्थना इत्युक्ते वयं देवं एतद् ददातु तद् ददातु इति प्रार्थयामः। देवं सर्वदा प्रार्थयामः। उत्तम आरोग्यार्थं प्रार्थयामः, उत्तमबुद्ध्यर्थं प्रार्थयामः देवं, न वा छात्राः? एवं प्रार्थनां कुर्वन्ति न वा? शालायां भवतु, शालायाम् असेम्ब्लि मध्ये कुर्वन्ति, कक्षायां कुर्वन्ति, गृहे कुर्वन्ति, यत्किमपि कार्यं भवतु वयं प्रार्थनां कृत्वा एव कार्यस्य आरम्भं कुर्मः। एवमेव प्रार्थना अस्माकं जीवनस्य अविभाज्य अङ्ग इति वक्तुं शक्यते। अतः प्रार्थनां कृत्वा इदानीं यः कोऽपि वाहनं चालयति चेत् सः नमस्कारं कृत्वा प्रार्थनां कृत्वा वाहनं चालनं करोति। तत्व भोजनसमये सर्वत्र वयं प्रार्थनां कुर्मः। एवं प्रत्यहं देवतानामसङ्कीर्तनेन अस्माकं श्रद्धा अधिका भवति। किं प्रयोजनं? प्रार्थनेन किं प्रयोजनम् इत्युक्ते देवानाम् अस्माकं शान्तिः लभ्यते, मनसि शान्तिः लभ्यते, देवस्य उपरि अस्माकं श्रद्धा अधिकं भवति। तदा वयं सुलभतया कार्यं कर्तुं शक्नुमः। अतः प्रार्थना अस्माकं जीवने अधिकमेव। प्रार्थनां कुर्मः चेत् अस्माकं कार्यं सुलभतया कर्तुं शक्नुमः। प्रार्थना, इदानीम् अहं प्रार्थना इति यदा वदामः, नवमकक्षायां प्रथमः पाठः अस्ति। किम् इति? शरणं प्रपद्ये इति पद्यपाठः। किमर्थं स्तुति करणीयं, प्रार्थना करणीयम् इति एव पाठः अस्ति। एवम् अस्मिन् पाठे केचन श्लोकाः दत्तम् अस्ति, पश्यामः छात्राः। इदानीं यत्किमपि कार्यं कुर्मः, प्रथमं कस्य वन्दनं कुर्मः? गणेशस्य वन्दनं कुर्मः, न वा छात्र? प्रथमपूजा गणेशस्य। यत्किमपि कार्यं भवतु, देवतापूजनं भवतु, यत्किमपि भवति चेत् आरम्भः किं भवति? वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा इति देवप्रार्थनां कुर्मः। अस्माकं कार्यं निर्विघ्नं करोतु इति देवं प्रार्थयामः, गणेशं प्रार्थयामः। नाम गणेश, प्रथमपूजा गणेशस्य भवति। सर्वदा यत्किमपि कार्यं भवतु, देवताकार्यं भवतु, सत्यनारायणपूजां करोति चेदपि प्रथमं गणेशं पूजां कृत्वा एव अन्यपूजां कुर्मः। अतः प्रथमपूजा गणेशस्य भवति। अतः वयम् अत्र एक नवमकक्षायाः श्लोकमेव पश्यामः। अत्र अस्ति, नमो नमः शर्वसुताय तस्मै, नमो नमो विघ्ननिवारकाय, नमो नमः शीघ्रवरप्रदाय, नमो नमः सर्वगणाधिपाय। कः अर्थः? नमो नमः शर्वसुताय तस्मै। शर्वसुता इत्युक्ते, शर्व इत्युक्ते शिवः। अत्र वदति शर्वसुताय तस्मै नमो नमः। तस्मै इत्युक्ते चतुर्थी विभक्ति, सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै अवनिगे इति वदामः कन्नडे। तथैव नमो नमः कस्मै नमः? शर्वसुताय, शिवस्य सुताय गणेशाय नमो नमः इति वदन्ति। नमो नमः विघ्ननिवारकाय, विघ्नं निवारणं करोति। गणेशः किं करोति? विघ्नं निवारणं करोति। तादृशविघ्ननिवारकं, विघ्न इत्युक्ते किम्? आब्स्टिकल्स्, कष्ट, अस्माकं जीवने ತೊಂದರೆ इति वदामः। एवं ತೊಂದರೆಯನ್ನು ನಿವಾರಣೆ ಮಾಡ್ತಕ್ಕಂಥ ನಮೋ ನಮೋ ವಿಘ್ನ ನಿವಾರಕಾಯ, ವಿಘ್ನಂ ನಿವಾರಯತಿ ಇತಿ ವಿಘ್ನ ನಿವಾರಕ,
विघ्नस्य निवारणं करोति गणेशः, अतः विघ्ननिवारकाय नमः इति वदन्तः सन्ति। अत्र किं वदन्ति? नमो नमः शीघ्रवरप्रदाय। गणेशः शीघ्रं वरं प्रदाति, वरं ददाति। यदा वयं प्रार्थनां कुर्मः चेत् गणेशः शीघ्रं वरं ददाति। भवन्तः जानन्ति, इदानीं गणेशपर्व आगच्छति चेत् अस्मिन् वर्षे न भवति। अस्माकम् एकः व्याधि, करोना व्याधितः न बालाः कुर्वन्ति, न चेत् मार्गे एव विद्यागणेश इति स्थापयित्वा भवन्तः सर्वे पूजां कुर्वन्ति गणेशस्य। इत्युक्ते गणेशः शीघ्रवरं ददाति, शीघ्रवरप्रदाय गणेशाय नमो नमः। नमो नमः सर्वगणाधिपाय। गणेशः सर्वगणानाम् अधिपः। अधिपः इत्युक्ते नायकः। शिवस्य गणः अस्ति नाम शिवस्य गणस्य नायकः अस्ति गणेशः। इत्युक्ते गणेशः पूर्वं भवतादृश एव आसीत् बालकः, नाम तस्य मुखं तथा एव आसीत्। भवन्तः जानन्ति गणेशस्य कथां, नाम तस्य आननं कथं गजस्य आननम् आगतम् इति भवन्तः जानन्ति। नाम शिव तस्य कण्ठस्य कर्तनं कृतवान्, तदा पुनः आगत्य गजाननस्य एतद् मुखं स्थापितम्, एवं कथं भवन्तः जानन्ति एव। तदा पार्वती दुःखिता भवति, मम पुत्रस्य शरीरं एवमेव कण्ठः किं भवति, मृगस्य कण्ठः, कोऽपि एतद् गौरवं न ददाति इति यदा वदति, सा शिवः वदति सः सर्वगणानाम् अधिपः भवति, प्रथमपूजा गणेशस्य भवति इति शिवः तस्य आशीर्वादं ददाति। एवं गणेशः सर्वगणानां, शिवस्य गणानाम् अधिपः, नायकः अस्ति इति अत्र वदन्तः सन्ति। एकवारं पश्यामः छात्राः, एकवारम् अहं पाठयामि, भवन्तः द्विवारं वदन्तु। नमो नमः शर्वसुताय तस्मै। नमो नमः शर्वसुताय तस्मै। नमो नमो विघ्ननिवारकाय। नमो नमो विघ्ननिवारकाय। नमो नमः शीघ्रवरप्रदाय। नमो नमः शीघ्रवरप्रदाय। नमो नमः सर्वगणाधिपाय। नमो नमः सर्वगणाधिपाय। ज्ञातः नाम कीदृशगणेशाय नमो नमः इति वदन्तः सन्ति? ಶರ್ವಸುತಾಯ, ಶಿವನ ಮಗನಾದ, ವಿಘ್ನಗಳನ್ನು, ನಮ್ಮ ತೊಂದರೆಗಳನ್ನು ನಾಶ ಮಾಡ್ತಕ್ಕಂಥ, ಬೇಗವಾಗಿ ಶೀಘ್ರವಾಗಿ ಎಲ್ಲರಿಗೆ ವರವನ್ನು ಕೊಡ್ತಕ್ಕಂಥ ಎಲ್ಲ ಗಣಗಳ ನಾಯಕನಾದ ಗಣೇಶನಿಗೆ ನಮಸ್ಕಾರः इति श्लोकस्य अर्थः भवति। अग्रे पश्यामः। अत्र पश्यतु, शर्वः इत्युक्ते शिवः, सुतः इत्युक्ते पुत्रः। शीघ्रं, वेगेन। शीघ्रं विरुद्धपदं किं भवति? मन्दं। शीघ्रं गच्छति, बालकः शीघ्रं गच्छति, बालकः मन्दं गच्छति, वेगेन गच्छति। अधिपः, अधिपः इत्युक्ते नायकः। तस्मै, तस्मै भवन्तः जानन्ति, पुल्लिङ्ग, चतुर्थी विभक्ति, एकवचनं नाम एवम्। अत्र पश्यतु छात्राः, अस्मिन् श्लोके एकः विषयः अस्ति। पश्यतु, अत्र सर्वत्र नमो नमः शर्वसुताय तस्मै, विघ्ननिवारकाय, शीघ्रवरप्रदाय, एवं तत्र सर्वत्र चतुर्थीविभक्तेः उपयोगः कृतः। कः अर्थः चतुर्थीविभक्तेः उपयोगः इत्युक्ते कः अर्थः अत्र? अत्र पश्यतु, शर्वसुताय, विघ्ननिवारकाय, शीघ्रवरप्रदाय, सर्वगणाधिपाय, चतुर्थीविभक्तेः उपयोगः कृतवन्तः। इत्युक्ते पाणिनिसूत्रानुसारेण यत्र नमः शब्दः आगच्छति तदा चतुर्थीविभक्तेः उपयोगः एव करणीयः इति नियमः भवति। ॐ नमः शिवाय भवन्तः श्रुतवन्तः नाम तादृश एकः श्लोकः अत्र दृश्यते। पश्यतु छात्राः, अत्र रामाय, रामभद्राय, रामचन्द्राय वेधसे, रघुनाथाय, नाथाय, सीताय पतये नमः। रामाय, रामभद्राय, रामाय चतुर्थी विभक्ति, रामभद्राय तत्रापि चतुर्थी विभक्ति, रामचन्द्राय वेधसे, अत्र सर्वत्र पश्यतु चतुर्थी विभक्तेः उपयोगं कृतं। रघुनाथाय, रघुनाथाय, नाथाय, सीताय पतये, इकारान्त पुल्लिङ्ग पति शब्दः, अतः पतये
नमः। भवन्तः गुरुब्रह्मश्लोकमपि जानन्ति, तत्र गुरवे नमः। गुरुशब्दस्य चतुर्थी विभक्ति गुरवे, गुरुब्रह्मा गुरुविष्णु यदा वदन्ति गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरुशब्दस्य चतुर्थी विभक्ति गुरवे नाम अतः यत्र नमः शब्दः आगच्छति तदा चतुर्थी विभक्तेः उपयोगः एव करणीयः इति नियमः। भवन्तः अभ्यासं कुर्वन्ति न वा छात्राः? अग्रे पश्यामः। पश्यतु, सरस्वती विद्यादेवते न वा? सरस्वतीं भवन्तः शालायामपि सरस्वतीपूजां कुर्वन्ति। यदा दशमकक्षा भवति तदा एतत् विदायसमारम्भे सरस्वतीपूजां कुर्वन्ति न वा? हाल् टिकेट् सर्वं स्थापयित्वा सरस्वतीपूजां कुर्वन्ति। सरस्वतीश्लोकम् एकं वयं पश्यामः। ॐ नमस्ते शारदे देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे। हाँ, इदानीं श्लोकं श्रुतं न वा छात्राः? नमस्ते शारदे देवी काश्मीरपुरवासिनि त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे। नमस्ते शारदे देवी। अत्र पश्यतु, शारदा देवी नमस्ते काश्मीरपुरवासिनी। भवती कुत्र वासं करोति? काश्मीरनगरे वासं करोति। किमर्थं? शारदे अत्र न भवति वा? शारदादेवी सरस्वती अत्र न भवति वा? भवति। इत्युक्ते पूर्वम् अस्माकं काश्मीरं भवन्तः जानन्ति, अस्माकं शिरः काश्मीरः। तत्र अनेक विद्वांसः काश्मीरे एव वासं कुर्वन्ति स्म। अतः तत्र किं वदति इत्युक्ते सरस्वती काश्मीरनगरे एव अस्ति, सर्वे विद्वांसः तत्र सन्ति इति, सरस्वती काश्मीरनगरे अस्ति इति जनानां चिन्तनमासीत्। अतः ते वदन्ति नमस्ते शारदादेवी काश्मीरपुरवासिनी, भवती काश्मीरपुरे वासं करोति, त्वाम् अहं प्रार्थये नित्यं। त्वां द्वितीयविभक्ति, अहं नानु, त्वां निन्ननु, अहं नानु प्रार्थये नित्यं, प्रतिदिनं प्रार्थनां करोमि। किम् इति? विद्यां बुद्धिं च देहि मे। विद्यां ददातु, बुद्धिं ददातु इति प्रार्थनां करोति। प्रार्थये, पश्यतु, लट् लकार आत्मनेपदी उत्तमपुरुषः भवति न वा? एवं नमस्ते नमः ते नमस्ते शारदा देवी शारदे देवी। अत्र किमर्थं शारदा इति नास्ति इत्युक्ते सम्बोधनविभक्ति। अत्र शारदे, हे शारदे, सीता शब्द हे सीते इति वदति न वा? अतः हे शारदे देवी सम्बोधनविभक्ति, अतः शारदे देवी इति अस्ति। काश्मीरपुरवासिनी, काश्मीरनगरे वासं करोति। त्वाम् अहं, ಕಾಶ್ಮೀರನಗರದಲ್ಲಿ ವಾಸ ಮಾಡುವ ಶಾರದಾ ದೇವಿ, ನಿನ್ನನ್ನು ನಾನು ನಿತ್ಯವೂ ವಿದ್ಯಾಬುದ್ಧಿ ಕೊಡೆಂದು ಪ್ರಾರ್ಥಿಸುತ್ತೇನೆ। ಏವಮೇವ ಏತಸ್ಯ ಅರ್ಥ ಭವತಿ। ಏಕವಾರಂ ಪಾಠಯಾಮಿ, ದ್ವಿವಾರಂ ವದಂತು ಛಾತ್ರಾಃ। ನಮಸ್ತೆ ಶಾರದೆ ದೇವಿ, ನಮಸ್ತೆ ಶಾರದೆ ದೇವಿ ಕಾಶ್ಮೀರಪುರವಾಸಿನಿ, ಕಾಶ್ಮೀರಪುರವಾಸಿನಿ त्वामहं प्रार्थये नित्यं, त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे, विद्यां बुद्धिं च देहि मे। प्रतिदिनं सरस्वती प्रार्थनां कुर्वन्तु छात्राः। विद्याबुद्धि ददाति न वा? अतः सरस्वती प्रार्थनां सर्वदा करणीयम्। अत्र व्याकरणविचारं पश्यतु। नमः ते, नमस्ते, तत्र विसर्गसन्धि भवति। अग्रे भवन्तः पठन्ति। त्वामहं, त्वाम् अहं, त्वामहं प्रार्थये, आत्मनेपदी उत्तमपुरुषे एकवचनं भवति। नित्यम् इत्युक्ते सर्वदा, नित्यमहं प्रार्थनां करोमि, भवन्तीं सर्वदा प्रार्थनां करोमि इति अत्र वदन्तः सन्ति। ओ, अत्र पश्यतु, कः एषः? कृष्णः न वा? कृष्णं पश्यामः चेत् आनन्दः भवति न वा? भवन्तः कृष्णः एव सन्ति न वा छात्राः? कृष्णस्य विषये एकं श्लोकं पश्यामः, शृण्मः। अत्र करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वट
पश्यतु कृष्ण कुत्र सुप्तवान् करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। पश्यतु कियत् सुन्दरं कृष्णस्य चित्रं कियत् सुन्दरमस्ति। पश्यतु कृष्णापि सुन्दरः। पश्यतु करारविन्देन पदारविन्दं। कर इत्युक्ते हस्तः, अरविन्द इत्युक्ते कमलम् इति अर्थः। पदारविन्दं पाद इत्युक्ते चरणम्। अत्र वदति करारविन्देन अरविन्दः इव करेण अरविन्द इव पादं गृहीतवान्। किं कुर्वन् अस्ति? अरविन्द इव मुखे विनिवेशयन्तं स्थापयन् अस्ति सः। कुत्र सुप्तवान् सः? वटस्य पत्रस्य पुटे शयानं। तादृश बालं मुकुन्दं मनसा स्मरामि। ಕಮಲದಂತಿರುವ ಕೈಯಿಂದ ಕಮಲದಂತಿರುವ ಕಾಲನ್ನು ಕಮಲದಂತಿರುವ ಮುಖದೊಳಗೆ ವಿನಿವೇಶಯಂತಂ ಹಾಕುತ್ತಿರುವ ಕೃಷ್ಣನನ್ನು ನಾನು ಸದಾ ಸ್ಮರಿಸುತ್ತೇನೆ. ಸಹ ಕುತ್ರ ಅಸ್ತಿ? ವಟಸ್ಯ ಪತ್ರಸ್ಯ ಪುಟೆ. ಆಲದ ಎಲೆಯ ಮೇಲೆ ಮಲಗಿದಂಥ ಕೃಷ್ಣನನ್ನು ನಾನು ಮುದ್ದಾದ ಕೃಷ್ಣ ಬಾಲಂ ಮುಕುಂದಂ. ಮುಕುಂದ ಇತ್ಯುಕ್ತೆ ಕೃಷ್ಣಃ ಇತಿ ಅರ್ಥಃ. मनसा स्मरामि पूर्ण मनसा अहं स्मरणं करोमि. स्मरामि पश्यतु उत्तमपुरुष लट्लकार उत्तमपुरुष एकवचन. स्मरामि स्मरावः स्मरामः अहं स्मरामि. यदा अहम् आगच्छति अहं स्मरामि इति वयम् उपयोगं कुर्मः. अर्थः ज्ञातः न वा छात्र? करारविन्देन पदारविन्दं मुखारविन्दे. मुख इत्युक्ते बायि. मुखारविन्दे विनिवेशयन्तं स्थापयन् अस्ति. पश्यतु स्थापयन् अस्ति न वा? वटस्य पत्रस्य पुटे शयानं. कुत्र सः शयनं करोति? वटस्य पत्रस्य पुटे शयानं. बालं मुकुन्दं मनसा स्मरामि. लघु लघु बालः तादृशकृष्णमहं सर्वदा स्मरामि इति वदन् अस्ति. अहम् एकवारं पाठयामि, भवन्तः अनुसरणं कुर्वन्तु. करारविन्देन पदारविन्दं करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि बालं मुकुन्दं मनसा स्मरामि. ज्ञातः न वा छात्राः? कृष्णः कुत्र शयनं कृतवान्? नाम कृष्णः इति यदा स्मरणं कुर्मः भगवद्गीता स्मरणम् आगच्छति न वा? भगवद्गीतां महाभारतयुद्धे कुरुक्षेत्रयुद्धे अर्जुनम् उक्तवान्, उपदेशं कृतवान्. तादृश लघुकृष्णः कथं भवति इति अत्र दर्शयन्तः सन्ति. कियत् सुन्दरं कृष्णम्. अस्तु अग्रे गच्छामः. अत्र पश्यतु करः इत्युक्ते हस्तः, अरविन्दः इत्युक्ते कमलं, मुकुन्द इत्युक्ते कृष्णः केशवः. अत्र स्मरामि लट् लकार उत्तमपुरुष एकवचनं. स्मरामि भवन्तः स्मरन्ति न वा छात्राः? अस्तु ज्ञातः न वा छात्राः? ज्ञातः? इदानीं प्रश्नं पश्यामः वा इदानीम्? अस्तु अग्रे वयं प्रश्नोत्तरं पश्यामः. एकवाक्येन उत्तरं लिखत. शर्वसुतः कः? काश्मीरपुरवासिनी का? मुकुन्दः कुत्र शयनं करोति? उत्तरं वदन्ति वा छात्राः? उत्तरं वदन्ति? पश्यामः वा? शर्वसुतः कः? शर्वसुतः गणेशः. काश्मीरपुरवासिनी का? काश्मीरपुरवासिनी शारदा देवी. मुकुन्दः कुत्र शयनं करोति? मुकुन्दः वटस्य पत्रस्य पुटे शयनं करोति. छात्राः लिखन्तु, लिखित्वा अभ्यासं कुर्वन्तु. अग्रे गच्छामः. अस्तु इदानीं चतुर्थं पदं लिखत. भवन्तः जानन्ति. अत्र पश्यतु काश्मीरपुरवासिनी शारदा.
सर्वगणाधिपः कः? चिन्तयन्तु चिन्तयन्तु। करः इत्युक्ते हस्तः, मुखम् इत्युक्ते बालं द्वितीयविभक्तिः। वटस्य उत्तरं चिन्तितं? काश्मीरपुरवासिनी का शारदा काश्मीरपुरवासिनी। सर्वगणाधिपः कः? गणेशः। करः हस्तः, मुखम् आननं, गजाननम् इति वदामः, आननं। बालं द्वितीयविभक्ति, वटस्य षष्ठीविभक्तिः। अतः लिखन्तु, सम्यक् अभ्यासं कुर्वन्तु। अग्रे गच्छामः। समानार्थकपदं लिखत। विघ्नः, इन्दुः, नभः, अरविन्दम्। विघ्नः इत्युक्ते विघ्ननिवारणं करोति इति वदामः। प्रत्यूहः इति विघ्नः इत्युक्ते प्रत्यूहः। आङ्ग्लभाषायाम् आब्स्टिकल्स् इति वदन्ति न वा, तथैव। इन्दुः इत्युक्ते चन्द्रः। अन्यः कः शब्दः भवन्तः जानन्ति छात्राः? सोमः, शशाङ्कः न वा? नभः, आकाशः, गगनं। नभः इत्युक्ते आकाश, प्रतिदिनं पश्यन्ति न वा, उपरि पश्यन्ति चेत् दृश्यते आकाशः, गगनम् इति अपि वदन्ति। अरविन्दम् इत्युक्ते कमलं, सरोज, राजीव, भिन्नभिन्ननामानि सन्ति एव। अरविन्दं, कमलं लिखितं। पश्यन्तु एकवारं पुनः। विघ्नः प्रत्यूहः, इन्दुः चन्द्रः, नभः आकाशः, अरविन्दं कमलम्। अग्रे पश्यामः छात्राः। विरुद्धार्थकपदं लिखत। अत्र शीघ्रम् अस्ति। शीघ्रम् एतस्य विरुद्धार्थकपदं किं भवति? धीरः, निन्दा। शब्दत्रयमस्ति, पश्यामः वा? शीघ्रं, मन्दं। सः शीघ्रं गच्छति, सः मन्दं गच्छति। शीघ्रं भोजनं करोति, मन्दं भोजनं करोति। जानाति न वा? धीरः, भीरुः, सः धीरनायकः, भीरुनायकः, हेडि इति वदन्ति न वा, तथैव। निन्दा, स्तुतिः। स्तुतिं कुर्मः, देवं स्तुतिं कुर्मः न वा? निन्दा, स्तुतिः। अग्रे गच्छामः। अन्यलिङ्गपदं लिखत। अत्र पश्यतु। तस्मै, देवः, बालः, एवं पुल्लिङ्गे अस्ति। इदानीं स्त्रीलिङ्गं पश्यामः। तस्मै, तस्यै, तस्मै ददातु, तस्यै ददातु। देवः, देवी, देवः किं भवति स्त्रीलिङ्गं? देवी। विसर्ग पुल्लिङ्गमस्ति, देवी। बालः किं भवति? बाला, स्त्रीलिङ्गं बाला। इदानीं समूहेतरपदं पश्यामः। समूहेतरपदं भवन्तः जानन्ति न वा? विजातीयपदं लिखत, आड् मेन् आड्, भवन्तः जानन्ति। अत्र पश्यतु। गणाधिपः, विघ्नेश्वरः, महेशः, गणेशः एवमस्ति। अनन्तरं नमस्ते, प्रपद्ये, प्रार्थये, स्मरामि एवमस्ति। नमः, रामः, बालः, पुत्रः एवमस्ति। इदानीं वदतु समूहेतरपदं। गणाधिपः, विघ्नेश्वरः, महेशः, गणेशः। कः विजातीयपदं? समूहेतरपदं किं भवति? गणाधिपः इत्युक्ते कः? गणेशः। विघ्नेश्वर इत्युक्ते गणेशः। महेश इत्युक्ते गणेशस्य पिता। गणेशः इत्युक्ते गणेशः। अत्र किं भवति? महेशः। समूहेतरपदं किं भवति? महेशः भवति। अत्र नमस्ते, प्रपद्ये, प्रार्थये, स्मरामि। अत्र किं भवति? पश्यति चेतेव ज्ञायते। सर्वत्र नमस्ते, प्रपद्ये, प्रार्थये इति अस्ति न वा? अत्र स्मरामि इकारान्तः भवति। लट्लकार परस्मैपदी, आत्मनेपदी व्यत्यासं भवन्तः जानन्ति। अनन्तरं नमः, रामः, बालः, पुत्रः, अन्य सर्वं नामपदमस्ति न वा? रामः, बालः, पुत्रः, नमः इति अव्ययमस्ति। अतः नमः समूहेतरपदं भवति। अस्तु, अग्रे गच्छामः। संयोज्य लिखत। अत्र किम् अस्ति? एकत्र गणेशः, शारदा, मुकुन्दः। आविभागे श्रीकृष्णः, शीघ्रवरप्रदः, काश्मीरपुरवासिनी। संयोज्यं कुर्मः। प्रयत्नं कुर्वन्ति छात्राः? प्रयत्नं कुर्वन्ति वा? कथं? गणेशः किं? गणेशः
शीघ्रवरप्रदः गणेशः सर्वदा शीघ्रवरप्रदः भवति शारदा काश्मीरपुरवासिनी शारदा काश्मीरपुरवासिनी मुकुन्दः श्रीकृष्णः मुकुन्द इत्युक्ते श्रीकृष्णस्य अन्येकनाम मुकुन्दः केशवः माधवः एवमेव वदन्ति मुकुन्दः श्रीकृष्णः वाक्यं रचयत इदानीं नमः त्वां पुत्रः वन्दे हा इदानीं वदन्तु नमः वाक्यरचनां करोतु नमः गणेशाय नमः यत्र कुत्रापि शिवदेवालयं गच्छति चेत् ॐ नमः शिवाय इति लिखन्ति नमः पश्यतु ॐ नमः शिवाय यदा नमः आगच्छति शिवाय चतुर्थीविभक्तेः उपयोगः कृतः भवन्तः कुर्वन्तु इदानीं नमः गुरवे नमः उत्तमं तथा कर्तुं शक्यते गणेशाय नमः अत्र पश्यतु गणेशाय नमः सुलभः वाक्यम् अत्र त्वां त्वाम् इत्युक्ते कः अर्थः त्वं शब्दस्य द्वितीयविभक्ति त्वं युवां यूयं त्वां कः अर्थः त्वाम् इत्युक्ते निन्नन्नु त्वां वाक्यं वदति वा किं वदन्ति मित्रा त्वां शिक्षकः पश्यति पश्यतु पाठं शृणोतु मित्रा त्वां शिक्षकः पश्यति त्वां माता पश्यति वदन्ति न वा पाठनसमये मित्र अन्यकार्यं करोति चेत् मित्रा त्वां शिक्षकः पश्यति पाठं शृणोतु अन्यकार्यं न करोतु अन्यगृहपाठं न लिखतु तथा वदन्ति न वा एवं त्वां निन्नन्नु त्वां शिक्षकः पश्यति पुत्रः कृष्णः वसुदेवस्य पुत्रः भवन्तः कस्य पुत्रः इति वदन्तु अहं गोपालस्य पुत्रः अहं महेशस्य पुत्रः वाक्यं कुर्वन्तु कर्तुं शक्यते कृष्णः वसुदेवस्य पुत्रः नाम वन्दे भारतमातरं वन्दे वन्दे भारतमातरं सर्वे भवन्तः श्रुतवन्तः न वा वन्दे भारतमातरं भारतमातरं वन्दे एवमेव वाक्यरचना इदानीं रेखाङ्कितपदम् आधारीकृत्य प्रश्नवाक्यनिर्माणं कुरुता प्रश्नवाक्यं करणीयम् अत्र शीघ्रवरप्रदाय नमो नमः शीघ्रवरप्रदाय नमो नमः मुकुन्दं मनसा स्मरामि बुद्धं शरणं गच्छामि अत्र वाक्यरचना अत्र प्रश्ननिर्माणं करणीयं शीघ्रवरप्रदाय नमो नमः कथं प्रश्न शीघ्रवरप्रदाय कः विभक्ति अस्ति चतुर्थी विभक्ति अस्ति अत्र प्रश्नः कः कौके कं कौकान् भवन्तः जानन्ति न वा केन काभ्यां कैः कस्मै काभ्यां केभ्यः न वा कः शब्दः कस्मै नमो नमः इति तत्र प्रश्नः भवति अत्र मुकुन्दं मनसा स्मरामि मनसा अत्र रेखाङ्कितमस्ति अतः कथं भवति अत्र मुकुन्दं केन स्मरामि मुकुन्दं मनसा स्मरामि अत्र बुद्धं शरणं गच्छामि कं शरणं गच्छामि बुद्धं शरणं गच्छामि कं शरणं गच्छामि बुद्धं शरणं गच्छामि इदानीं ज्ञातः न वा छात्राः एवं वयं यत् किमपि कार्यं कुर्मः देवं प्रार्थयित्वा एव प्रार्थनां कुर्मः इति भवतः प्रथमपाठे केचन श्लोकाः दत्ताः सन्ति अतः श्लोकान् प्रतिदिनम् अभ्यासं कुर्वन्तु प्रतिदिनं कण्ठपाठं कुर्वन्तु यत्किमपि कार्यं करोति चेत् देवस्य प्रार्थनां कुर्वन्तु इति अहं वदामि सर्वेषां धन्यवादः शुभं भूयात् अहं मधुश्री अस्मि राजाजिनगरे विद्यमानाः अजम्पशन् प्रौढशालायां शिक्षिका अस्मि धन्यवादः।